ओम श्रीगुरुभ्यो नमः। हरि ओम। या कक्षायां प्रवर्तनानि प्रवृत्त्यनुकूल व्यापारत्वं प्रवर्तनात्वम् अनुकूलत्वं च जीवत्वम् एवं विषयः तत्र गतः। तत्र व्याख्यानानुरोधेनापि कौस्तुभस्थः विचारः दृष्टः। प्रेरयितुरधर्मः व्यापारः प्रवर्तयितुर्पुरुषनिष्ठः ग्राह्यः। प्रवृत्त्यनुकूलत्वं किमर्थं भवति प्रवृत्तिः परसमवेता ग्राह्या इत्येवं कौस्तुभे यद्यद्दलसार्थक्यमुक्तम् अस्ति तदत्र व्याख्याने तदपि अस्माभिः दृष्टमासीत्। इदानीं प्रकृते उपयोज्यते यच्च लोके पुरुषाश्रये प्रकृते उपयोज्यते नाम प्रवर्तनात्वं समन्वयः कथम् इत्येवं प्रवृत्त्यनुकूलव्यापारत्वं किं निष्ठं भवति लोके वेदे इत्येवं प्रकृते उपयोज्यते तच्चेत् पुरुषाशयेति पुरुषाशयः इच्छा आशयः नाम इच्छा पुरुषस्य या इच्छा अस्ति तस्याम् इच्छायाम् एतत् प्रवर्तनात्वमस्ति एवम् तादृश इच्छावृत्ति तद्वृत्ति आचार्यप्रेरितोऽहं गामानयामि मत्प्रवृत्त्यनुकूलव्यापारवानयम् इत्यादि व्यवहारसहकृतः विधिनिमन्त्रण इत्यादि पाणिन्यनुशासनात् प्रवृत्त्यनुकूलव्यापाररूपायां प्रवर्तनायां लिङ्गादेश शक्तिः पुरुषाशयः इच्छा तद्वृत्तिः भवति। पुरुषाशय वृत्ति तादृश इच्छावृत्ति इत्येवं तत्र स्वीकर्तुं शक्यते। तत्र प्रदर्श्यते अनुकूलत्वं कथम् इत्यादि वक्तव्यं खलु प्रवृत्त्यनुकूलत्वम् इच्छायाः कथं भवेत् इत्यादि विषयस्य तदर्थमत्र उक्तम् आचार्यप्रेरितोऽहं गामान् मत्प्रवृत्त्यनुकूलव्यापारवानयम् इत्यादि व्यवहारः अस्ति आचार्ये तथा प्रवर्तकत्वव्यवहारः अस्ति आचार्ये प्रवर्तकत्वव्यवहारः स्वस्मिन् यः प्रयोज्यः तत्र प्रेरितत्वव्यवहारः अस्ति तदन्यथानुपपत्य आचार्ये प्रवर्तकत्वव्यवहारः वक्तुं शक्यते तदेव अत्र उक्तं मत्प्रवृत्त्यनुकूलव्यापारवानयम् इत्यपि वक्तुं शक्यते तुल्यमिति विद्यते अस्यैव विपरीततया निरूपणे क्रियमाणे मत्प्रवृत्त्यनुकूलव्यापारवानयम् इत्येवं व्यवहारः अस्ति तादृशव्यवहारस्य सहकारित्वं स्वीकृत्य विधिनिमन्त्रण इत्यादि अनुशासनानुरोधेन पुरुषेच्छा या वर्तते प्रवर्तकस्य इच्छा या वर्तते सा च प्रवृत्त्यनुकूलरूप इति अवधारिता अस्ति अनुशासनानुरोधेन तादृशप्रवर्तनायां शक्तिः इत्यपि अवधारितमस्ति तर्हि प्रवर्तनायां लिङ्गादेः शक्तिः स्वीकर्तुं शक्यते स च व्यापारः गुर्विच्छया अहं प्रवृत्तः न तु स्वेच्छया इति व्यवहारात् लोके इच्छेव भवानेन किमर्थं प्रवृत्तः मोह इच्छा अस्ति इति कृत्वा मया क्रियते मम तु स्वेच्छा नास्ति इत्येवं व्यवहारः लोके तत्र असकर्तृकः इति कृत्वा तादृशव्यवहारानुरोधेन इच्छा एव व्यापारः इति स्वीक्रियते एवञ्च पाणिन्यनुशासनस्य निरुक्तार्थ उपष्टम्भकतया प्रदर्शनयुक्तमेव पाणिन्यनुशासनं विधिनिमन्त्रणामन्त्रणमित्यादि निरुक्तार्थ उपष्टम्भकतया निरुक्तः यः अर्थः प्रवृत्त्यनुकूलव्यापारः प्रवर्तन इत्यादि यः अर्थः एतावता प्रतिपादितः तादृश अर्थ उपष्टम्भकतया तत्सम्बन्धितया प्रदर्शनं पाणिन्यनुशासनम् अस्मन् मते युक्तमेव इति यत् प्रदर्शनं तत्र युज्यते एव तस्यापि मदुक्तार्थकत्वाद्विभावः पाणिन्यनुशासनात् तस्यापि मदुक्तार्थकत्वं नाम पूज्यपादैः यः अंशः निरूपितः तदर्थकत्वमेव अस्ति इत्येव लोके इत्युक्तेः आशयं विषदयति वेदे च तच्च लोके पुरुषाशयवृत्तिः वेदे च तदभावादिच्छाभिन्नस्य कस्यचित् प्रवर्तनात्वं भवति लोके इति प्रकृते अयं विषयः वस्तुतः विवक्षितः नास्ति वेदसम्बन्धित्वेन निरूपणीयम्
अतः लोके इत्यनेन अन्यत्र वेदे तावत् अन्यथा अस्ति इति ज्ञायते। आशयः कः वस्तुतः इति विशदे वेदे च स्वर्थे चः तु अर्थे इत्येव च इति शब्दः वेदे च इत्यस्य वेदे तु इत्यर्थः वैलक्षण्यं प्रतिपादनीयम्। वैलक्षण्यप्रतिपादनकाले तु शब्दः सामान्यतः प्रयुज्यते। लोके पुरुषाशये वृत्ति वेदे तु तदभावात् इत्येवं वक्तव्यं भवति। अतः च छः छः इत्यनेन चकारः इत्यर्थः। तत्र एवं सामान्यतः अनुकरणकाले भविष्यति। तु अर्थे तु इति शब्दः यथा वैलक्षण्य प्रदर्शनार्थं युज्यते तस्मिन् अर्थे अत्र चकारः प्रयुक्तः इत्येवम् अभिप्रायः। नाम चकारस्थाने तुकारः पठनीयः इत्येवम्। तदभावात् प्रवर्तकपुरुषाभावात् वेदे च तदभावात् नाम वेदे तु प्रवर्तकपुरुषो नास्ति तदीय इच्छापि नास्ति इति कस्यचित् शब्दनिष्ठस्य अलौकिकधर्मस्य उक्तञ्च अर्थवादाधिकरणे भाट्टदीपिकायां लिङ्गाद्यर्थः लोके पुरुषाश्रयः वेदे तदभावात् लिङ्गादिशब्दनिष्ठः एव कश्चित् धर्मः इत्येवम्। अतः इच्छाभिन्नस्य कस्यचित् कः सः इदानीं विशेषतः अग्रे विचार्यते सामान्यतः शब्दनिष्ठः इति भाट्टदीपिकायां तथा शब्दनिष्ठस्य अलौकिकस्य धर्मस्य एतत् बोध्यं प्रवर्तनार्थं बोध्यम् कश्चिदिति अनेन अलौकिकत्वम् उक्तम् इति तद् व्याख्याने प्रभावल्यां शब्दबद्धः। लिङ्गाद्यर्थः लोके पुरुषाश्रयः वेदे तदभावात् लिङ्गादिशब्दनिष्ठः एव कश्चित् धर्मः इति कश्चित् इत्यनेन अलौकिकत्वम् उक्तम् इति तद्व्याख्याने कश्चिदिति को वर्तते इति चेत् अत्र प्रभावल्याम् अस्ति न क्षन्तव्यः भाट्टदीपिकायाम् अस्ति कश्चित् धर्मः इत्येतत् अस्ति तादृश कश्चिदिति पदेन अलौकिकत्वं उक्तं भवति इति एतैः तथा निरूपितमस्ति इति शम्भोभट्टैः तथा उक्तम् इत्येवं प्रवर्तनायाः सामान्यतः एतत् स्वरूपं निरूपितम्। इदानीं मण्डनमिश्र-पार्थसारथिमिश्रमत निरूपणमस्ति। अत्रापि इष्टसाधनत्वमेव प्रवर्तनात्वेन रूपेण वेदे लिङ्गाद्यर्थः इति मण्डनमिश्रः अर्थभावनाभिधान अनुकूलायाः लिङ्गादिनिष्ठशक्तेः एव अभिधाख्यायाः प्रवर्तनात्वेन रूपेण वेदे लिङ्गवाच्यत्वं परिकल्प्य तज्ज्ञानस्य प्रवृत्तिं प्रति कारणत्वमात्रं कल्प्यते इति तु पार्थसारथिः। अत्र मतभेदः मीमांसकानां प्रदर्श्यते। अत्रापि इष्टसाधनत्वमेव प्रवर्तनात्वेन रूपेण वेदे लिङ्गाद्यर्थः इति मण्डनमिश्रः वेदे पुरुषो नास्ति तर्हि पुरुषाशयः इत्येवं वक्तुं न शक्यते। तस्मात् अतिरिक्त कश्चन इच्छाभिन्नस्य कस्यचित् इत्येवं तत्र उक्तं शब्दादिवृत्तिः अलौकिकः धर्मः इत्येवं किञ्चित् कल्पनीयं स्यात्। तदपेक्षया विधेः प्रवर्तनात्वेन प्रवर्तनायां शक्तिर्भवतु प्रवर्तना नाम का इति चेत् इष्टसाधनत्वम् एवं इति मण्डनमिश्राणाम् अभिप्रायः। इष्टसाधनत्वमेव प्रवर्तनात्वेन रूपेण वेदे लिङ्गाद्यर्थः इत्येव लोके पुरुषाशयवृत्ति इत्यादि वक्तुं शक्यते परन्तु अत्र तथा वक्तुं पुरुषाश्रयः प्रवर्तन इत्येवं वक्तुं शक्येत परन्तु वेदे पुरुषः नाङ्गीक्रियते इति अत्र इष्टसाधनत्वमेव प्रवर्तनात्वेन रूपेण विध्यर्थः यत्किञ्चित् युष्माभिः कल्पनीयम् शब्दवृत्ति कश्चन धर्मः कल्पनीयः तदपेक्षया प्रसिद्धमिष्टसाधनत्वमेव प्रवर्तनात्वेन रूपेण प्रवर्तनाय स्वीक्रियताम् इष्टसाधनत्वेन इष्टसाधनत्वस्य ग्रहणं मास्तु प्रवर्तनात्वेन रूपेण इष्टसाधनत्वस्य ग्रहणं भवतु इति अतः अयमेव लिङ्गाद्यर्थः इति मण्डनमिश्राणाम् अभिप्रायः। यतोहि इष्टसाधनत्वस्य एतत् क्लुप्तं प्रवृत्त्यनुकूलव्यापारत्वं क्लुप्तम्
कश्चित् धर्मः सः पूर्वतया कल्पनीयः। शब्दे कश्चित् धर्मः अस्ति, सः धर्मः एव प्रवृत्त्यनुकूलो भवति इत्यादि कल्पनीयं। सः पदार्थः न क्लुप्तः, तस्य पदार्थस्य शब्दवृत्तित्वं न क्लुप्तम्, अनन्तरं प्रवृत्त्यनुकूलत्वं न क्लुप्तम्, नाम तादृशलिङ्गवाच्यत्वमपि न क्लुप्तम् इत्येतत् सर्वं कल्पनीयं भवति। अंशचतुष्टयं कल्पनीयं भवति। पदार्थोऽपि न क्लुप्तः, शब्दे वर्तते इत्यपि न क्लुप्तम्, तस्य प्रवृत्त्यनुकूलत्वमिति धर्मोऽपि न क्लुप्तः, नाम प्रवृत्तिं प्रति कारणत्वमित्याद्यंशोऽपि तत्र प्रयोजकत्वमित्याद्यंशोऽपि न क्लुप्तः, लिङ्पदवाच्यत्वमपि तत्र न क्लुप्तः, यतोहि अतिरिक्ततया सर्वं कल्प्यमानमस्ति इति। तादृशकल्पनाचतुष्टयम् आपद्यते इत्येतदपेक्षया इष्टसाधनत्वस्य सर्वं क्लुप्तमस्ति। सर्वं नाम इष्टसाधनत्वमिति पदार्थः क्लिप्तः, स च धात्वर्थे वर्तते इत्येति क्लिप्तं। शब्दनिष्ठत्वमेव इति नास्ति, अतः शब्दनिष्ठत्वम् उच्यते। अस्माभिः यद्योग्यं तत् स्वीक्रियते। धात्वर्थवृत्तित्वं क्लुप्तं, प्रवृत्त्यनुकूलत्वमपि क्लुप्तं, लिङ्गवाच्यत्वं परं प्रवर्तनात्वेन रूपेण कल्पनीयम्। अतः ईषद्लाघवमस्ति। किञ्च सामान्यतः प्रवर्तना परनिष्ठा भवति। परनिष्ठा नाम शब्दापेक्षे अतिरिक्त एव अन्यत्र लोके तावत् यः शब्दं सामान्यतः वदति तन्निष्ठा प्रवर्तना आसीत्। अत्र तावत् शब्दनिष्ठा एव भविष्यति इत्येवं वैरूप्यं भवति। इदानीं तावत् तथा न, लोकेऽपि शब्दातिरिक्त पुरुषनिष्ठा प्रवर्तना, इदानीमपि शब्दातिरिक्त धात्वर्थनिष्ठा प्रवर्तना इति अन्यनिष्ठत्वमपि प्रवर्तनायाः सुलभतया उपपादितं भवति। अतः इष्टसाधनत्वमेव प्रवर्तनात्वेन रूपेण वेदे लिङ्गाद्यर्थः भवति। इदमपि अत्र नाम पाणिन्यनुशासनमपि न त्यक्तं भवति। प्रवर्तना इति पाणिन्यनुशासनमपि अस्माभिः स्वीकृतम्, परन्तु इष्टसाधनत्वमेव सः अर्थः भवति इति यदि स्वीक्रियते चेदपि उपपादितुं शक्यते। वेदे तु इच्छा न भवति इत्युक्ते एतादृशं किञ्चित् कल्पनीयम् आपतति इत्येवम् अभिप्रायः इति मण्डनमिश्राणाम् अभिप्रायः। पार्थसारथिमिश्राणाम् अभिप्रायः अत्र निरूप्यते। अर्थभावनाभिधान अनुकूलायाः लिङ्गादिनिष्ठशक्तेः एव अभिधाख्यायाः प्रवर्तनात्वेन रूपेण वेदे लिङ्गवाच्यत्वं परिकल्प्यते। इदानीम् अर्थभावन अभिधान अनुकूलायाः लिङ्गादिनिष्ठशक्तेः, अर्थभावना नाम प्रवृत्तिः, अस्तु आख्यातेन बुध्यमान व्यापारविशेषः। यतोहि प्रवृत्तिः इति पार्थसारथिमिश्रैः न स्वीक्रियते। अर्थभावना नाम प्रवृत्तिः अपि भवितुमर्हति, व्यापारसामान्यमिति तैः उच्यते। अस्तु, आर्थी भावना या वर्तते तस्याः आर्थ्याः भावनायाः अभिधानं नाम इदानीं पदार्थोपस्थितिः इति एवं स्वीकर्तुं शक्यते। तादृश अभिधान अनुकूल, तादृशपदार्थोपस्थित्यनुकूला या लिङ्गादिनिष्ठा शक्तिरस्ति, नाम आख्यातादिनिष्ठाया शक्तिः, यादृशशक्तिवशात् अर्थभावनायाः उपस्थितिर्भवति। आख्यातेन आर्थ्याः भावनायाः उपस्थितिर्भवति, तत्र शक्तिः, यादृशी शक्तिः सहकारिणी अस्ति, सा शक्तिरेव अभिधाख्याया शक्तिरस्ति। पदवृत्तिः शक्तिः इत्युच्यते। तादृशपदवृत्तिरूपिणी या शक्तिरस्ति, सैव शक्तिः प्रवर्तनात्वेन रूपेण वेदे लिङ्गवाच्य इति भवतु इति पार्थसारथिमिश्राणाम् अभिप्रायः। इदानीं घटपदस्य घटत्वे शक्तिरस्ति इति सामान्यतः उच्यते। तत्र मीमांसकानां कथं रीतिर्भवति इति चेत् पदे शक्तिः अस्ति इत्युच्यते। नैयायिकमते सामान्यतः अर्थे शक्तिः, घटपदस्य घटरूपे अर्थे शक्तिः इति। मीमांसकास्तावत् अर्थे शक्तिरिति न वदन्ति, अर्थाभिधानानुकूला शक्तिः पदे अस्ति इति वदन्ति। तर्हि घटत्व उपस्थित्यर्थं या पदवृत्तिः, शक्तिरूपिणी पदवृत्तिः
पदे अस्ति तादृशी शक्तिः एव अत्र तादृशी शक्तिरत्र विवक्षिता परन्तु अत्र घटपदं न ग्राह्यम् आख्यातं ग्राह्यं लिङ्गादि इत्युक्तं तादृश लिङ्गादिपदं ग्राह्यम् आख्यातमित्यपि न लिङ्गादिपदं ग्राह्यम् इति तदपि कथमस्ति यतोहि लिङ् पदम् आख्यातमिति अभेदः एव यतोहि लिङ् पदापेक्षे आख्यातं पृथक् दर्शयितुं न शक्यते इत्येवम् अतः अभेदः एव परन्तु लिङ् इत्येव शब्दप्रयोगः युज्यते आख्यातमित्युच्यते चेत् पचति इत्यादौ अपि किं स्यात् एतस्य बोधस्य प्रवर्तनायाः बोधस्य तन्नेष्यते लिङ्गादिषु विद्यमाना या अर्थभावन उपस्थापन अनुकूला या शक्तिः पदवृत्तिरूपिणी शक्तिः सैव शक्तिः अभिधारूपिणी अस्ति शक्तेः कृतेव अभिधा इत्युच्यते अभिधाख्यायाः शक्तेः एव प्रवर्तनात्वेन रूपेण लिङ्गवाच्यत्वं स्वीक्रियते इत्येवम् इयं शक्तिस्तावत् क्लुप्ता अस्ति शब्दनिष्ठत्वम् अपेक्षते इति मीमांसकानाम् आशयः शाब्दिभावना इत्युच्यते शब्दसम्बन्धिनी भावना शाब्दिभावना इत्यादि व्यवहारः अस्तु तर्हि शब्दनिष्ठत्वम् अपेक्षते वा तर्हि अतिरिक्तधर्मकल्पनम् इत्यादि मास्तु पूर्वं तथा अलौकिकः धर्मः इत्यादि पूर्वमुक्तं तथा किमपि मास्तु अलौकिकादिकल्पनं मास्तु तादृशशब्दे शक्तिः काचन वर्तते अर्थभावन उपस्थापनानुकूला शक्तिरस्ति लिङ्गादिषु तादृशलिङ्गादिनिष्ठा शक्तिः इयं शक्तिः प्रसिद्धा एव लोके क्लुप्ता एव तस्याः शक्तेः शब्दनिष्ठत्वमपि क्लुप्तं लिङ्गादिनिष्ठत्वमपि क्लुप्तं किं न क्लुप्तम् इति चेत् लिङ्वाच्यत्वं न क्लुप्तम् अतः किं स्वीकुर्मः प्रवर्तनात्वेन रूपेण वैदिकस्थले सा शक्तिरेव लिङ्वाच्या भवति इति इत्येवं स्वीकुर्मः लिङ्निष्ठाया शक्तिः सैव लिङ्वाच्या भवति इति स्वीकुर्मः इत्येवम् स्ववृत्तिधर्मः एव स्ववाच्यो भविष्यति इत्येवम् एवं तदपि प्रवर्तनात्वेन रूपेण लिङ्वाच्या अस्ति सा शक्तिः इत्येवं स्वीक्रियते चेत् अनुपपत्तिर्नास्ति अतिरिक्तधर्मकल्पनापेक्षया क्लुप्तस्य ग्रहणे लाघवमस्ति केवलं किं कल्पनीयम् अस्मिन् मते लिङ्वाच्यत्वम् एकं नूतनतया कल्पनीयम् तस्याः शक्तेः लिङ्वाच्यत्वं न क्लुप्तम् इतोपि तज्ज्ञानस्य प्रवृत्तिं प्रति कारणत्वमात्रं कल्प्यते तज्ज्ञानस्य तादृशशक्तिज्ञानस्य पदार्थोपस्थितिं प्रति कारणत्वं क्लिप्तमस्ति परन्तु प्रवृत्तिं प्रत्यपि कारणत्वम् इदानीं कल्पनीयमिति लाघवम् अत्र अंशद्वयं कल्पनीयं प्रवर्तनात्वेन रूपेण वेदे लिङ्गवाच्यत्वं कल्पनीयं तज्ज्ञानस्य तादृशशक्तिज्ञानस्य पदार्थोपस्थितिं प्रति कारणत्वं क्लुप्तं चेदपि प्रवृत्तिं प्रति कारणत्वं न क्लुप्तम् अयम् अंशोऽपि अत्र कल्पनीयः इत्येव अंशद्वयमत्र कल्पनीयं मात्रम् इत्यनेन मया तु एतावदेव कल्पनीयं ये अलौकिकाः धर्माः इति वदन्ति तेषां मते कल्पना चतुष्टयं भवति पदार्थः स्वरूपतः कल्पनीयः शब्दवृत्तित्वं कल्पनीयम् इत्यादि गौरवं मम तु तथा नास्ति पदार्थः स्वरूपतः प्रसिद्धः शब्दवृत्तित्वमपि सिद्धम् केवलं वैदिकस्थले प्रवर्तनात्वेन रूपेण लिङ्गवाच्यत्वं प्रवृत्तिं प्रति कारणत्वम् तज्ज्ञानस्य प्रवृत्तिं प्रति कारणत्वम् इत्यंशद्वयं कल्पनीयमिति लाघवं मात्रपदेन अंशः द्योत्यते इति पार्थसारथिमिश्राणाम् अभिप्रायः अत्र व्याख्यानम् ननु वेदे अलौकिकः धर्मः न लिङ्गवाच्यः कल्पनीयः तत्रापि इष्टसाधनत्वस्यैव तद्वाच्यत्वस्वीकारः वैदिकस्थलेपि अलौकिकधर्मः लिङ्गवाच्यः इत्यादि कल्पनायाः अपेक्षा नास्ति पूर्वं तथा व्याख्याने उक्तं शम्भो पूज्यपादानाम् अलौकिकः धर्मः कश्चित् धर्मः इत्यनेन अलौकिकः धर्मः अभिप्रेतः अस्ति इत्येवं पूर्वं निरूपितं शम्भुभट्टैः पूज्यपादानाम् आशयः विवृतः आसीत् तादृश अलौकिकधर्मः लिङ्गवाच्यः कल्पनीयः इत्यादि नास्ति तत्रापि इष्टसाधनत्वस्यैव तद्वाच्यत्वं स्वीकारः
तत्रापि नाम वैदिकस्थलेपि इष्टसाधनत्वमेव लिङ्वाच्यं भवतु इत्येवम्। पाणिन्यनुशासनम् अस्माकमप्यनुकूलमेव इति वादिनां मण्डनमिश्रादीनां मतमुपक्षिपम्। अत्र पाणिनिमतं तर्हि कथम् उपपादनीयं विधिनिमन्त्रणमित्यादिषु स्थलेषु भाष्यकृद्भिः स्पष्टतया प्रेरणम् इत्यादि लिखितमस्ति। अन्यथा अत्र भर्तृहरिणापि तथा लिखितमस्ति वाक्यप्रयोगे। इच्छा इत्येव सामान्यतः अवगम्यते। इदं कथम् उपपादनीयमिति अस्माकं मतेपि तत् उपादयितुं शक्यते इत्यभिप्रायेण मण्डनमिश्रः स्वस्य आशयं शोधयन्ति। पाणिन्यनुशासनम् अस्माकमप्यनुकूलमेव इति वदन्ति। तेषाम् अत्र मतं निरूप्यते इति मण्डनमिश्राणां मतम् उपक्षिपति अत्रापि वेदेपि इत्यर्थः। तथा च प्रवर्तना लिङ्गर्थः इत्युक्ते इष्टसाधनत्वविध्यर्थः इत्यर्थादायाति। अस्तु, तत्र अनुशासनानुरोधेन प्रवर्तना लिङ्गर्थः इति उच्यते। भवतु प्रवर्तना लिङ्गर्थः, तत् इष्टसाधनत्वं विध्यर्थः इत्येव अर्थः लभ्यते। प्रवर्तनानाम् इष्टसाधनत्वमित्येव लभ्यते। अतः प्रवर्तनात्वेन रूपेण तदेव लिङ्गाद्यर्थः इति पाणिन्यनुशासनं न केवलं भवतः एव अनुकूलं किन्तु अस्माकमपि इति भवति। प्रवर्तना नाम प्रवृत्त्यनुकूलव्यापारः। शब्द प्र उपसर्गपूर्वक ऋतुवर्तनधातोः निच् प्रत्ययः अस्ति। निच् अनन्तरं युच् वर्तते, भावे युच् अस्ति। प्र उपसर्गपूर्वक ऋतुवर्तनधातोः प्रवृत्तिः अर्थः। निच् इत्यस्य अनुकूल इत्याद्यर्थः, अनुकूलव्यापारः अर्थः। युच् अस्ति निच् इत्यनेन अनुकूलत्वमिति लभ्यते। युच् भावे युच् अस्ति इति कृत्वा अनुकूलव्यापारः इति लभ्यते। तर्हि प्रवर्तना लिङ्गर्थः यदि उच्यते, प्रवृत्त्यनुकूलव्यापारः लिङ्गर्थः इत्युक्तं भवति। तर्हि प्रवृत्त्यनुकूलव्यापारः इत्यनेन इष्टसाधनत्वमपि स्वीकर्तुं शक्यते। एकान्ततः इच्छा एव ग्राह्या इत्यादि निर्बन्धः नास्ति। इत्येव यदि स्वीक्रियते तर्हि लौकिकस्थले इच्छा घटते, वैदिकस्थले तु इच्छा न घटते इति एवं वैरूप्यं स्यात्। अतः तत्र इष्टसाधनत्वमपि स्वीकर्तुं शक्यते। शब्दस्वारस्यम् अत्र इष्टसाधनत्वेऽप्यस्ति, प्रवृत्त्यनुकूलव्यापारत्वम् इष्टसाधनत्वस्याप्यस्ति एव। अतः तत् मतं अस्माकं मतेऽपि उपपादयितुं शक्यते। प्रवर्तनात्वेन रूपेण तदेव लिङ्गाद्यर्थः इति पाणिन्यनुशासनं न केवलं भवतः एव अनुकूलं किन्तु अस्माकमपि इति भावः। शब्द अनुरोधेन तत्र पद धातुः प्रत्ययः उपसर्गः धातुः प्रत्ययः इत्याद्यनुरोधेन यः अर्थः लभ्यते सः अर्थः इष्टसाधनत्वपरत्वेनापि नेतुं शक्यते। अतः पाणिन्यनुशासनम् अस्मन्मतेऽपि उपपादयितुं शक्यते एव। मण्डनमिश्राः इति इत्थं हि विधिविवेकी तदीया कारिका। पुंसां नेष्टाभ्युपायत्वात् क्रियास्वन्यः प्रवर्तकः प्रवृत्तिहेतुं धर्मं च प्रवदन्ति प्रवर्तनाम् इति। इष्टाभ्युपायत्वात् अन्यः क्रियासु प्रवर्तकः न पुंसाम्। इष्ट अभ्युपायः नाम इष्टसाधनत्वम्, अभ्युपायः नाम साधनम्। इष्टसाधनत्वात् अन्यः क्रियास्वन्यः इत्यस्ति। पुंसां क्रियासु नाम क्रियायाम् अनुष्ठाने प्रवृत्त्यर्थम् इष्टाभ्युपायत्वात् अन्यः प्रवर्तकः नास्ति। क्रियायां प्रवृत्तो पुंसां तत्र प्रवृत्त्यर्थम् अन्यः प्रवर्तकः कश्चन नास्ति। कस्मादपेक्ष्य अन्यः नास्ति? इष्टसाधनत्वापेक्ष्य अन्यः प्रवर्तकः नास्ति। पुंसान्नेष्टाभ्युपायत्वात् क्रियास्वन्यः प्रवर्तकः प्रवृत्तिहेतुं धर्मं च प्रवदन्ति प्रवर्तनाम्। प्रवृत्तिहेतुभूतः धर्मः इष्टसाधनत्वम् इत्येव इति। अतः सा इष्टसाधनत्वं प्रवृत्तिहेतुभूतमप्यस्ति, प्रवर्तनामित्यपि च वदन्ति। प्रवृत्तिहेतुभूतो धर्मोऽपि इष्टसाधनत्वमेव।
प्रवर्तनापि इष्टसाधनत्वमेव इति लोके तथा प्रसिद्धिरस्ति इति मण्डनमिश्राणां विधिविवेके एवं कारिका अस्ति। अपौरुषेये वेदेऽपि मत्प्रवृत्त्यनुकूलव्यापारवानयं विधिः इति व्यवहारात् तेषाञ्च विद्यादीनाम् अचेतनत्वेन तादृश इच्छायाः असम्भवात् यागादिगत इष्टसाधनत्वस्य प्रवृत्त्यनुकूलत्वेन ज्ञातत्वात् तस्यैव प्रवर्तनात्वेन रूपेण बोधः इदमिश्राश्रयः। इदानीम् इच्छा इति स्वीक्रियते कः श्रमः भवति इति निरूप्यते। अपौरुषेयवेदे अपि मत्प्रवृत्त्यनुकूलव्यापारवान् अयं विधिः इति व्यवहारः अस्ति एव। यथा लोके उच्यते आचार्यः मत्प्रवृत्त्यनुकूलव्यापारवान् इत्येवमुच्यते। तदनुरोधेन आचार्यस्य इच्छा विधिः इति उक्तं लौकिकस्थले। तद्वत् वेदस्थलेऽप्यस्ति वैदिकस्थलेऽप्यस्ति मत्प्रवृत्त्यनुकूलव्यापारवान् अयं विधिः। अन्यत्र तावत् आचार्यः अत्र तावत् अयं विधिः मत्प्रवृत्त्यनुकूलव्यापारवान् अयम् इति अस्ति व्यवहारः। तर्हि तेषां विद्यादीनाम् अचेतनत्वेन तादृश इच्छायाः असम्भवात्। अत्र विधिः इति स्थाने आचार्यः इत्यासीत् लोके आचार्यः मत्प्रवृत्त्यनुकूलव्यापारवान्। तदनुरोधेन आचार्यस्य इच्छा अध्यापकस्य इच्छा एव प्रवर्तन इति पूर्वं स्वीकृतं। परन्तु अत्र विधिः अस्ति। व्यापारवान् अयं विधिः इत्यस्ति। विधिः अचेतनः अस्ति, शब्दः अस्ति, शब्दस्य चैतन्यं न स्वीक्रियते। अचेतने तादृशी इच्छा भवितुं नार्हति। प्रवृत्त्यनुकूल इच्छा भवितुं नार्हति इति कृत्वा असम्भवः अस्ति वैदिकस्थले। अतः यागादिगत इष्टसाधनत्वस्य प्रवृत्त्यनुकूलत्वेन ज्ञातत्वात् तस्यैव प्रवर्तनात्वेन रूपेण बोधः इति स्वीक्रियते। मण्डनमिश्राणाम् अभिप्रायः अस्ति। यागादौ विद्यमानं यद् इष्टसाधनत्वं तस्य प्रवृत्त्यनुकूलत्वं दृष्टमेव अस्ति। इष्टसाधनत्वं क्रियागत इष्टसाधनत्वं ज्ञानद्वारा प्रवृत्तिं प्रत्यनुकूलमेव। अतः इदम् अयमंशः ज्ञातः एव अस्ति। नूतनतया अत्र कल्पनायाः प्रसक्तिर्नास्ति। अतः तस्यैव प्रवर्तनात्वेन रूपेण बोधः इति इत्येवं प्रवर्तनात्वमपि क्लुप्तं नाम इष्टसाधनत्वस्य प्रवर्तनात्वमपि क्लुप्तं परन्तु तेन रूपेण लिङ्पदात् इष्टसाधनत्वं बुध्यते इत्यंशः न क्लुप्तः तदेकं मया कल्प्यते। अयमंशः एकः कल्पनीयो भवति मण्डनमिश्राणाम् अंशः। अत्र अभिधा भावनामाहुरन्यामेव लिङ्गादयः इति भावार्थाधिकरणवार्तिकादपि अयमर्थः लभ्यते। भट्टपादानां कुमारिलभट्टपादानामपि अयमाश्रयः अस्ति इत्येवं वक्तुं शक्यते। यतोहि अभिधा भावनामाहुरन्यामेव लिङ्गादयः इति भावार्थाधिकरणे यद्वार्तिकमस्ति तादृशवार्तिकादपि अयमर्थः अस्माभिर्लम्भयितुं शक्यते। अयमर्थो नाम इष्टसाधनत्वमेव विध्यर्थः इत्ययमंशः वार्तिककारसम्मतोऽप्यस्ति इत्येवं वार्तिकादप्ययमर्थः लभ्यते। कथम्? अभिधा भावनामाहुः इत्यस्ति। अभिधा नाम का इति चेत् अभिधीयते असौ इत्यभिधा समीहितसाधनता। अर्थः अभिधा अभिधीयते असौ असौ पदार्थः अभिधीयते पदेन अभिधीयते इति अभिधा। अभिधा शब्दस्य पदार्थः इत्यर्थः। इदानीम् अभिधीयते असौ कर्मणि व्युत्पत्तिः स्वीक्रियते। तर्हि अभिधा शब्दस्य पदार्थः अर्थो भवति। तर्हि कः अर्थः? अभिधा शब्दस्य समीहितसाधनत्वम् अर्थः। समीहितसाधनत्वं नाम इष्टसाधनत्वम् इत्येवं। सैव प्रवर्तनात्वेन अभिहिता पुरुषप्रवृत्तिं भावयति इति भावना। अभिधा एव भावना। अभिधा च असौ भावना च अभिधा भावना इत्येवं कर्मधारयसमासः एतेषां पक्षे विवक्षितः। मण्डनमिश्राणं विवक्षितः अस्ति। या अभिधा सैव भावना इत्येवम्। अभिधा नाम अर्थः इष्टसाधनत्वम् इति। इष्टसाधनत्वमेव भावना इत्युच्यते। भावना इति इष्टसाधनत्वे भावना इति शब्दप्रयोगः कथम् इत्येतदर्थं तत्र उक्तम्।
सैव प्रवर्तनात्वेन अभिहिता सती पुरुषप्रवृत्तिं भावयति। सा या समीहितसाधनता अस्ति, सा समीहितसाधनता इष्टसाधनता प्रवर्तनात्वेन रूपेण बुद्धा सती पुरुषस्य प्रवृत्तिं सम्पादयति। भावयति नाम सम्पादयति। यस्मात् पुरुषस्य प्रवृत्तिं सम्पादयति तस्मादेव भावयति, तस्मादेव सा भावना इति वक्तुं शक्यते। अतः इष्टसाधनता एव भावना। अभिधा च असौ भावना च अभिधा भावना। ताम् अभिधा भावनाम् आहुः, ताम् लिङ्गादयः आहुः इति तदर्थः। ताम् अभिधा भावनाम् इष्टसाधनतां पुरुषप्रवृत्त्यनुकूलरूपाम् इष्टसाधनतां लिङ्गादयः अन्यामेव भावनां लिङ्गादयः आहुः। अन्या भावना नाम सामान्यतः अर्थभावनापेक्षया अन्या भावना अस्ति, तां लिङ्गादयः आहुः इत्येव। इत्यनेन इष्टसाधनत्वमेव विध्यर्थः इति वार्तिककाराणामप्यभिप्रायः अस्ति इति वक्तुं शक्यते। इति एतेषां मण्डनमिश्राणाम् अत्र मतं निरूपितम्। इदानीं पार्थसारथिमिश्राणां मतं निरूप्यते। षष्ठे स्वर्गकामाधिकरणे शास्त्रदीपिकायां पार्थसारथिमिश्रैः एवमुक्तम्। तत्प्रथमतः मण्डनमिश्राणां मतमुक्त्वा पार्थसारथिमिश्राणां मतमुक्तमासीत्। मण्डनमिश्रमतनिरूपणं समाप्तं व्याख्याने। पार्थसारथिमिश्रमतम्। स्वर्गकामाधिकरणे शास्त्रदीपिकायां षष्ठाध्याये पार्थसारथिमिश्रैः एवमुक्तम्। लिङ्गादयः विधिं भावनाञ्च अभिदधति, प्रवर्तनारूपश्च विधिः, प्रवृत्तिहेतुश्च व्यापारः प्रवर्तन। कस्य पुनरसौ प्रवर्तनारूपो व्यापारः? शब्दस्य इति ब्रूमः। तस्य सन्निहितत्वात् अपरस्य च अप्रतीतेः। शब्दकर्तृकस्य अर्थप्रतिपादनरूपस्य व्यापारस्य प्रवर्तनारूपत्वं सम्पादयितुं तद्विषयभूतायाः भावनायाः पुरुषार्थभाव्यत्वं निश्चीयते इति। तदनुसृत्य आह अर्थभावनेति। अर्थभावनाभिधानानुकूलायाः शक्तेः लिङ्गादिनिष्ठशक्तेः इति अवतरणिका अत्र दत्ता। पार्थसारथिमिश्रैः शास्त्रदीपिकायाम् एवं लिखितम्। लिङ्गादयः विधिं भावनाञ्च अभिदधति। लिङ्गादिशब्दाः विधेः बोधमपि जनयन्ति, भावनायाः बोधमपि जनयन्ति। अभिदधति अभिधानं कुर्वन्ति, विध्यभिधानमपि कुर्वन्ति, भावनाभिधानमपि कुर्वन्ति। अत्र विधिर्नाम प्रवर्तनारूपः अस्ति। विधिः प्रवर्तनारूपः। अयमंशः सर्वसिद्धः ब्रह्ममतसिद्धः। विधिः प्रवर्तनारूपः। प्रवर्तना नाम का? प्रवृत्तिहेतुर्व्यापारः। प्रवृत्तिहेतुर्व्यापारः प्रवर्तन। विधिश्च प्रवर्तनारूपः। इदानीं व्यापारः नाम कस्य व्यापारः इत्येवं भविष्यति। कस्य पुनरसौ प्रवर्तनारूपः व्यापारः अस्ति इति चेत् वेदे अन्यः नोपलभ्यते इति शब्दस्य इति ब्रूमः। अयं शब्दस्यैव कश्चन व्यापारः अस्ति। प्रवृत्तिहेतुव्यापारः शब्दस्यैव अस्ति इति स्वीकुर्मः। अयं कथं निश्चीयते युष्माभिः इति चेत् तस्य सन्निहितत्वात् अपरस्य च अप्रतीतेः। शब्दः सन्निहितः। इदानीं अत्र एतद् वाक्यं श्रुत्वा पुरुषः प्रवर्तते, तत्र कः हेतुः इति विचिन्त्यमाने शब्दः सन्निहितः। वाक्यं श्रुत्वा प्रवर्तते तर्हि वाक्यं सन्निहितम्, अतः सन्निहितत्वमस्ति शब्दस्य। अपरस्य च अप्रतीतेः। अपरं किञ्चिदस्ति तत्र प्रवृत्त्यनुकूलव्यापारः, प्रवर्तनारूपव्यापारः, अन्यनिष्ठः कश्चित् सम्भाव्यते इति अन्यस्य कस्यचित् तथा प्रतीतिर्नास्ति इति कृत्वा शब्दस्य अयं प्रवर्तनारूपः व्यापारः इति उन्नेतुं शक्यते। शब्दस्यापि कीदृशः व्यापारः इति चेत् तत्र उच्यते शब्दकर्तृकस्य अर्थप्रतिपादनरूपस्य व्यापारस्य प्रवर्तनारूपत्वं सम्पादयितुं तद्विषयभूतायाः भावनायाः पुरुषार्थभाव्यत्वं निश्चीयते। शब्दकर्तृक अर्थप्रतिपादनरूपव्यापारः। शब्दः अर्थं प्रतिपादयति इति स्वीकुर्मः। शब्दः अर्थं प्रतिपादयति। शब्दः इति प्रथमा अस्ति, प्रथमायाः कर्तृत्वमर्थः। अतः शब्दः अर्थं प्रतिपादयति, तर्हि प्रतिपादनक्रियां प्रति शब्दः कर्ता अस्ति। शब्दकर्तृक
अर्थप्रतिपादनम् स्पष्टं शब्दः रामः ग्रामं गच्छति इत्यत्र रामकर्तृकं गमनमिति भवति तद्वत् शब्दः अर्थं प्रतिपादयति इति यदि स्वीक्रियते शब्दकर्तृक अर्थप्रतिपादनमिति लभ्यते शब्दकर्तृकस्य अर्थप्रतिपादनरूपस्य व्यापारस्य प्रवर्तनारूपत्वं सम्पादयितुं नाम शब्दकर्तृकः कश्चन अर्थप्रतिपादनव्यापारः अर्थप्रतिपादनं नाम किम् अर्थप्रतिपत्त्यनुकूलव्यापारः इत्येवं स च शब्दनिष्ठो लिङ्गादिरूपः भवति तस्य प्रवर्तनारूपत्वं सम्पादयितुं तद्विषयीभूतायाः भावनायाः पुरुषार्थभाव्यत्वं निश्चीयते अत्र षष्ठे स्वर्गात्कामाधिकरणे स्वर्गः एव फलमिति निश्चेतव्यमस्ति यागस्य साध्यत्वं नास्ति फलस्य साध्यत्वं पुरुषार्थस्य एव तत्र साध्यत्वमस्ति इति अतः तत्र भावनायाः तद्विषयीभूतायाः भावनायाः नाम आर्थभावनायाः पुरुषार्थभाव्यत्वं निश्चीयते किमर्थम् शब्दरूप अन्यः कश्चन तत्र व्यापारो नास्ति शब्दस्य व्यापारः अस्ति प्रतिपादन अनुकूलव्यापारः अस्ति अर्थप्रतिपत्त्यनुकूलव्यापारः अस्ति तादृशव्यापारस्य प्रवर्तनारूपत्वं सम्पादनीयमस्ति इदं कदा घटते इति चेत् अर्थभावनायाः पुरुषार्थभाव्यत्वमस्ति चेत् घटते यदि अर्थभावनायाः पुरुषार्थभाव्यत्वं नास्ति शब्दगत अर्थप्रतिपत्त्यनुकूलव्यापारस्य प्रवर्तनात्वं वयं वक्तुं न प्रभवामः इत्येव अतः तत्र पुरुषार्थभाव्यत्वं अर्थभावनायाः निश्चीयते तन्निश्चित्य पुरुषार्थभाव्यत्वमस्ति चेत् इष्ट तादृश किमुच्यते इष्टं किञ्चित् लब्धम् इष्टं किञ्चित् लब्धं चेत् प्रवृत्तिः वक्तुं शक्यते जनानां प्रवृत्तिः इष्टम् अभिलक्ष्य भवति तर्हि अर्थभावनायाः पुरुषार्थः भाव्यरूपः अस्ति चेत् इष्टं किञ्चित् तत्र लब्धमस्ति इति कृत्वा तादृश इष्टम् अभिलक्ष्य पुरुषाणां प्रवृत्तिर्भवति तदनुकूलव्यापारः शब्दस्य वक्तुं शक्यते इत्येवम् अतः तादृश प्रतिपत्त्यनुकूलव्यापारस्य प्रवर्तनारूपत्वं सम्पादनार्थमेव अत्र पुरुषार्थभाव्यत्वं भावनायां निश्चीयते इत्येवं कथितम् तर्हि अत्र शब्दवृत्तिधर्मः एव प्रवर्तना इत्यंशः तत्र अवगन्तुं शक्यते पार्थसारथिमध्ये तदनुसृत्य आह अर्थभावनयति इति एवं पार्थसारथि मिश्रमतानुरोधेन अस्माभिः एतत् अवतरणिका दत्ता शब्दसम्बन्धी व्यापारः एव शब्दनिष्ठः कश्चन व्यापारः एव अर्थभावनयति एवम् अभिधाभावना इत्येवं वार्तिकादप्ययमर्थः लभ्यते इदानीं तैः स्वमतस्य निरूपणं तत्र कृतं वार्तिकं तर्हि कथम् उपपादयति तत्र भट्टपादैः मानिलभट्टपादैः अभिधाभावनामाहुरन्यामेव लिङ्गादरेः इत्युक्तं तर्हि इदं वार्तिकम् अस्मिन् पक्षे कथं घटते पूर्वं तावत् इष्टसाधनत्वपरत्वेन नीतम् अभिधीयते असौ इत्यभिधा इत्यादि यदि अस्मिन्नपि मते तद् घटते वार्तिकम् अभिधाभावना इत्यादि वार्तिकादपि अयमर्थः लभ्यते वार्तिकविरोधोऽपि नास्ति कथमयमर्थो लभ्यते अभिधा शब्दस्य कर्तरि करणे वा व्युत्पत्तौ अभिधायाः शब्दस्य भावना इत्यर्थः लभ्यते तस्य भावे कर्मणि वा व्युत्पत्तौ अभिधात्मिका अर्थभावनाभिधानानुकूला लिङ्गादिनिष्ठा अभिधाख्या भावना इत्यर्थो लभ्यते तत्र पूर्वम् अभिधीयते असौ इत्येवम् उक्तम् अभिधा शब्दस्य कर्तरि करणे वा व्युत्पत्तिः स्वीक्रियते तर्हि अभिधायाः शब्दस्य भावना इत्यर्थः लब्धुं शक्यते इति कर्तरि करणे इति अनेन अभिधीयते इत्यभिधा अयम् अभिदधाति इत्यभिधा अनेन अभिधीयते इत्यभिधा नाम इदानीं करणे व्युत्पत्तिः अनेन येन अभिधीयते सः अभिधा भवति सः पदार्थः अथवा यः अभिदधाति सः अभिधा भवति केन अभिधीयते अर्थः पदेन अभिधीयते शब्देन अभिधीयते अथवा इति करणे
करणव्युत्पत्तौ अभिधा नाम शब्दः इति भवति। यदि कर्तरि स्वीक्रियते कः अभिदधाति इति चेत् अर्थः पदं शब्दः अर्थम् अभिदधाति। कर्तरि व्युत्पत्ति स्वीक्रियते चेदपि अभिधा शब्दस्य शब्दः इत्येव अर्थः प्रतीयते। तर्हि अभिधा इति शब्दस्य शब्दः एव अर्थः कर्तरि वा करणे वा व्युत्पत्ति स्वीक्रियमाणे। तस्मात् अभिधायाः भावना अभिधा भावना अभिधायाः नाम शब्दस्य भावना इत्यर्थः। कर्तरि वा करणे वा व्युत्पत्ति स्वीक्रियते चेत् अभिधा शब्दस्य कः अर्थः लभ्यते इति अयमर्थः अभिधा भावना इति। अभिधा नाम शब्दः शब्दस्य भावना शब्दवृत्तिव्यापारः इत्यर्थः वक्तुं शक्यते। अभिधायाः शब्दस्य भावना इत्यर्थः। तस्य भावे कर्मणि वा व्युत्पत्ति स्वीक्रियते व्युत्पत्तौ अभिधात्मिका अर्थभावना अभिधानानुकूला लिङ्गादिनिष्ठा अभिधाख्या भावना इत्यर्थः। अभिधीयते इत्यभिधा भावे यदि व्युत्पत्तिः अभिधीयते इत्यभिधा नाम अत्र एतत् भवति किं भवति भावे यदि व्युत्पत्तिः स्वीक्रियते शक्तिः इत्यर्थः लभ्यते। अभिधीयते अभिधीयते नाम अभिधा एव अभिधा नाम शक्तिः इत्येवं। कर्मणि व्युत्पत्तिः स्वीक्रियते अभिधीयते असौ इति कर्मणि व्युत्पत्तिः स्वीक्रियते तर्हि तत्र अर्थः इति लभ्यते अर्थसम्बन्धी भावना इत्येवम्। भावे स्वीक्रियते चेत् शक्तिः इत्यर्थः लभ्यते। कर्मणि व्युत्पत्ति स्वीक्रियते अभिधीयते असौ कः अभिधीयते पदार्थः अभिधीयते। तर्हि भावे व्युत्पत्तौ शक्तिः इति लभ्यते कर्मणि व्युत्पत्तौ पदार्थः इति लभ्यते। अतः उभयथापि अभिधात्मिका अर्थभावना अभिधानानुकूला लिङ्गादिनिष्ठा अभिधाख्या भावना इत्यर्थः। भावे व्युत्पत्तौ तावत् अभिधात्मिका भावना अभिधा एव भावना इत्येवं भवति। अभिधा नाम शक्तिः शक्तिरेव भावना इत्येव पार्थसारथिमिश्रमतं तस्मात् शक्तिरेव भावना। पूर्वं तावत् कर्तरिकरणे व्युत्पत्तिः यद्यस्ति कर्तरि वा करणे वा आसीत् अभिधायाः भावना अभिधा भावना। अस्माभिः को चिन्त्यते इति चेत् वार्तिकं चिन्त्यते अभिधा भावनामाहुः इत्यत्र अस्माकं विचारः जायते अस्ति। इदं कथम् उपपादनीयं कर्तरिकरणे व्युत्पत्तौ अभिधायाः भावना अभिधा भावना अभिधा नाम शब्दः इति भवति। भावे व्युत्पत्तिः स्वीक्रियते अभिधा नाम शक्तिः अभिधात्मिका भावना इति अभिधा एव भावना अत एव अभिधात्मिका लिङ्गादिनिष्ठा भावना अभिधाख्या भावना इत्येव लभ्यते। कर्मणि व्युत्पत्तिः स्वीक्रियते अभिधीयते असौ तत्र पदार्थः अभिधीयते तस्य अनुकूला भावना इत्येवम्। अतः अर्थभावना अभिधानानुकूला इत्येवं भवति। कर्मणि व्युत्पत्तिः स्वीक्रियते अभिधा नाम पदमिति भवति न क्षन्तव्यः पदार्थः इति भवति। यतोहि पदेन अर्थः अभिधीयते कर्मणि प्रयोगः अस्ति तर्हि अर्थः अभिधा शब्दस्य कर्मणि व्युत्पत्तौ अर्थः भवति। अभिधा शब्दस्य कर्मणि व्युत्पत्तौ पदार्थः अर्थः भवति। तादृशपदार्थः कः अर्थभावना अर्थभावना अभिधानानुकूला या लिङ्गादिनिष्ठा भावना सा अभिधा भावना इत्युच्यते इत्येवं। चतस्रषु अपि व्युत्पत्तिषु कर्तरि वा भवतु करणे वा भवतु भावे वा भवतु कर्मणि वा भवतु सर्वत्र शब्दवृत्तिधर्मः इत्यंशः व्यवस्थापयितुं शक्यते। तथा च प्रवर्तनात्वेन रूपेण अभिधा रूपा शक्तिरेव लिङ्गाद्यर्थः इति भावः। प्रवर्तनात्वेन रूपेण नाम तस्याः एव प्रवर्तनात्वं स्वीक्रियते। प्रवर्तनात्वेन रूपेण अभिधा रूपाया शक्तिः नाम भावे स्वीकृत्य उच्यते। अभिधा रूपाया शक्तिः पदनिष्ठाया शक्तिः लिङ्गादिनिष्ठाया शक्तिः सैव लिङ्गाद्यर्थः इति भावः स्पष्टम्। अभिधा भावनाम् आहुः लिङ्गादयः अन्यामेव अभिधा भावनाम् आहुः लिङ्गादयः इत्येवं। लिङ्गादयः तां भावना तत्र प्रवर्तना नाम लिङ्निष्ठा शक्तिः इत्येवम् अर्थः लभ्यते। तदा लिङ्गादिनिष्ठशक्तेः इत्यर्थः। लिङ्गादिनिष्ठशक्तेरेव अभिधाख्यायाः प्रवर्तनात्वेन इत्येवम्।
प्रवर्तनात्वेन रूपेण इति। तथा च प्रवर्तनायाः लिङ्गर्थत्वप्रतिपादनपरं पाणिन्यनुशासनम् अस्माकमप्यनुकूलमेव इति भावः। प्रवर्तनात्वम् इति यत् स्वीक्रियते पाणिन्यनुशासनम् अस्माभिरप्युपपादितं भवति। भवद्भिरपि शब्दवृत्तिः कश्चन धर्मः कल्प्यते, तत्र प्रवर्तनात्वं क्लुप्तं वा इति चेत् न क्लुप्तम्, युष्माभिरपि कल्प्यते एव। तर्हि क्लुप्तभूतायां शक्तौ एव तत् कल्प्यताम् इत्येव। पाणिन्यनुशासन उपपादनार्थं शक्तौ एव प्रवर्तनात्वं प्रकल्प्य लिङ्गवाच्यत्वं प्रकल्प्यते इत्येव। करणत्वमात्रमिति अनेन स्वमते लाघवं द्योतयति। अन्यथा अतिरिक्तधर्मान्तरकल्पने तत्सद्भावः, तस्य च प्रवृत्तिहेतुत्वं, लिङ्गादिनिष्ठत्वं, तल्लक्ष्यत्वम् इति स्वीकारे गौरवं स्पष्टमेव इति बोध्यम्। मया तु कारणत्वमात्रं कल्प्यते, मात्रशब्देन किम् एतन्मते लाघवमस्ति इति द्योत्यते। परमते तावत् ये अलौकिकधर्मं स्वीकुर्वन्ति तेषां मते अतिरिक्तधर्मान्तरकल्पने धर्मान्तरं यदि कल्प्यते चेत् तत् सद्भावः कल्पनीयः, सः अस्ति, धर्मान्तरं किञ्चिदस्ति इति प्रमाणान्तरेण ज्ञेयम्। विद्यमानस्य धर्मान्तरस्य प्रवृत्तिहेतुत्वमपि कल्पनीयं, लोकतः न सिद्धः अयमंशः। तस्य लिङ्गादिनिष्ठत्वम् एव अपि कल्पनीयं, शब्दनिष्ठत्वम्, अन्यथा सः धर्मः निरालम्बनः स्यात्। किञ्चित् अधिकरणकः अपेक्षते, लिङ्गादिनिष्ठत्वं कल्पनीयं, तल्लक्ष्यत्वम्, यतोहि अस्य अयम् अंशः न लोकतः क्लुप्तः, अतः पाणिन्यनुशासनेन अयम् अंशः सिद्धः इति वक्तुं न शक्यते। यतोहि कथमस्ति, सिद्धे शब्दार्थसम्बन्धे इत्येव प्रथमं वार्तिकमस्ति व्याकरणे, अतः शब्दः अर्थः सम्बन्धः सर्वेपि सिद्धाः इति। अत्र तावत् युष्माभिर्नूतनः पदार्थः कल्प्यते चेत् तत्र विधिशब्दस्य शक्तिः न क्लुप्ता अस्ति, अतः तल्लक्ष्यत्वं नाम लिङ्पदेन अयमंशः लक्षणीयः स्यात्, शक्त्या बोद्धुं न शक्यते। यतोहि ये पदार्थाः शब्दाः लोके सिद्धाः तेषां सम्बन्धः क्लुप्तः अस्ति, अत्र तु अर्थः युष्माभिर्नूतनतया कल्प्यते, अतः लिङ्वाच्यत्वं न लिङ्लक्ष्यत्वं तत्र भवता स्वीकार्यम् इत्यादि गौरवं परमते अस्ति इति। अस्मन्मते तथा गौरवं नास्तीत्यंशः अत्र द्योत्यते इत्येवं पार्थसारथिमिश्रमतस्य निरूपणं कृतम्। वस्तुतः पार्थसारथिमिश्राणां कः अभिप्रायः इत्यग्रे उच्यते, तत् अग्रिमकक्षायां भवतु। नमस्कारः।